महिषासुरवधः। ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिमरुण क्षौमां शिरोमालिकाम् रक्तालिप्तपयोधरां जपवटीम् विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटाम् वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच। निहन्यमानम् तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरकोपाद्ययो योद्धुमथाम्बिकाम्। स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः। तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारम् चैव वाजिनाम्। चिच्छेद च धनुः सद्यो ध्वजम् चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः। सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत ताम् देवीम् खड्गचर्मधरोऽसुरः। सिंहमाहत्य खड्गेन तीक्ष्णदारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान्। तस्या खड्गो भुज।